श्रीमते राघवेन्द्राय सर्वाभीष्टप्रदायिने मन्त्रालय निवासाघवेन्द्र भवता तव सुप्रभातम् स्पष्टार्थकैरनतिविस्तृतसूक्ष्मवाक्यैः सूत्रार्थभासकमवेक्ष्य च तन्त्रदीपम् व्यासो यशोभिरभिगूढगते सदाजम् श्रीराघवेन्द्र भवता तव सुप्रभातम् स्वस्वीयशास्त्रगतमर्थमतोऽधिकम् च दृष्ट्वा यदीयकृतिषु प्रणयाति नम्राः अर्चन्ति पाणिनिमुखाय मगाधबोधाः श्रीराघवेन्द्र भवता तव सुप्रभातम् रम्या सुधा परिमलोल्लसिता चकाशे सच्चन्द्रिकापि शुशुभे विलसत्प्रकाशा टीकाश्चले सुरभितैः स्फुटभावदीपैः श्रीराघवेन्द्र भवता तव सुप्रभातम् रम्यार्थरत्नपरिभूषित सर्वगात्री सर्वाश्रुतिस्वशिरसा सहितेन्दिराजम् आरोप्य रक्षति सदा निगमान्तराज्ये श्रीराघवेन्द्र भवता तव सुप्रभातम् श्रीवेङ्कटार्यवरतिम् मणगोपिकाम्बा दम्पत्यनुत्तमतपःफलवैणिगाग्र्या दारिद्र्यदुःखभजभञ्जन पुण्यमूर्ते श्रीराघवेन्द्र भवता तव सुप्रभातम् आनन्दतीर्थ जगतीर्थ कवीन्द्रतीर्थाः श्रीरामचन्द्र विबुधेन्द्र जयीन्द्र तीर्थाः आशीष्यतम् प्रददति स्पृहयन्ति यस्मै श्रीराघवेन्द्र भवता तव सुप्रभातम् वादीन्द्रतीर्थ सुमतीन्द्र मुखास्तुवन्ति कर्मन्दिनो गुरुगुणस्तवनैरुदारैः त्वाम् पश्यताननुगृहाण दयार्द्रदृष्ट्या श्रीराघवेन्द्र भवता तव सुप्रभातम् गार्हस्थ्यमुत्तममयाचितलब्धभृत्या कष्टेन योनिरवहोह्यधुनाश्रितान् स्वान् सर्वेष्टलाभपरिपुष्टतनून् करोषि श्रीराघवेन्द्र भवता